मे सदा। नमो नमः। तो अस्माभिः द्वादशवृत्तानि दृष्टानि। इन्द्रवज्रा, उपेन्द्रवज्रा, उपजाति, ततः रथोद्धता, अ, मालिनी, हरिणी, शालिनी, वंशस्थ, भुजङ्गप्रयातं, तोटकं वृत्तं, ततः वसन्ततिलका, अ, पञ्चचामरः, तथा शिखरिणी। Uh, इमानि द्वादश वृत्तानि अस्माभिः अधीतानि खलु। yeah. तत् गृहकार्यमपि कर्तव्यमासीत् वा? Grahakaryam, sir. हा, होम्वर्क् आसीत् वा किमपि? I missed the last class, sir. I don't think so, but I'm not sure. Nandini ji or हा, ओके, नो नो इश्यू। वी विल गो विथ नेक्स्ट वृत्तम्। एकवारं गतकक्षायाम् अस्माभिः किं किम् अधीतं तत् एकवारं कृत्वा अग्रे सरामः। वसन्ततिलका इति वृत्तमासीत्। तस्य लक्षणम् उक्त्वा अहम् अग्रे सरामि। एकं लक्षणम् उदाहरणं च। उक्तावसन्ततिलकातभजा जगौगः। उक्तावसन्ततिलकातभजा जगौगः। उक्तावसन्ततिलकातभजा जगौगः। उक्तावसन्ततिलकातभजा जगौगः। गङ्गातरङ्गरमणीयजटाकलापम् गौरीनिरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथम् इति वसन्ततिलकायाः उदाहरणं। तत्र प्रातस्मरामि स्तोत्रम्। तत्र नीतिशतकतः कानिचन पद्यानि अस्माभिः दृष्टानि। ललितापञ्चरत्नमपि अस्यामेव अस्मिन्नेव वृत्ते वर्तते। इवन् शिवस्य प्रातस्मरणमपि। अग्रिममासीत् मालिनी। ननमययुतेयं मालिनी भोगिलोकैः। ननमययुतेयं मालिनी भोगिलोकैः। वटविटपि समीपे भूमिभागे निषन्नं सकलमुनिजनानां ज्ञानदातारमारात्। त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि इति मालिनी। ततः असितगिरिसमं स्यात् तज्जलं सिन्धुपात्रे, अथवा करचरणकृतं वा कायजं कर्मजं वा। इमानि पद्यानि मालिनीवृत्ते सन्ति। पञ्चचामरः अपि दृष्टः। जरौ जरौ जगाविदं वदन्ति पञ्चचामरम्। जरौ जरौ जगाविदं वदन्ति पञ्चचामरम्। मुदाकरात्तमोदकं सदा विमुक्तिसाधकम्। कलाधरावतंसकं विलासिलोकरक्षकम् इति पञ्चचामर। ट्यून् कदाचित् भिन्ना अपि शक्यते। यथा मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम्। यू कैन गो विथ दैट ट्यून आल्सो। शिखरिणी अस्ति अपि दृष्टः आसीत्। रसैरुद्रैः यमनसफलागशिखरिणी। रसैरुद्रैः यमनसफलागशिखरिणी इति शिखरिणी वृत्तौ। शिव शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि।
अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति इति सौन्दर्यलहरितः। तथा महिम्नस्तोत्रम् इतोपि बहूनि स्तोत्राणि अत्र शिखरिणिवृत्तौ भवन्ति, शिखरिणिवृत्ते भवन्ति। अधुना अग्रे गच्छामः। मन्दाक्रान्ता, मन्दाक्रान्ता मध्ये कालिदासेन लिखितः मेघदूतः वर्तते खलु, मेघदूतम् सम्पूर्णं मेघदूतम् अस्मिन्नेव वृत्ते वर्तते। यतोहि मन्दाक्रान्ताः गच्छति गजवत्, शनैः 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 अयं गच्छति इति कृत्वा यक्ष यः आसीत् तस्य कालक्रमणं बहु शनैः शनैः भवति स्म। नाम एक निमेषः वर्षवद् भाति स्म। कस्मात्? सः वीरः मध्ये आसीत् इति कृत्वा एकक्षणः तस्य कृते वर्षवत् भाति स्म इति तद्दर्शयितुम् अस्य मन्द आक्रान्तवृत्तस्य तत्र उपयोगः दृश्यते मेघदूते। अस्तु, तस्य लक्षणं किं? लक्षणम् एवं वर्तते। मन्दाक्रान्ता षडधि जलधि षड्गैर्घ्नौ भौनतौ ताद्गुरुश्चेत् मन्दाक्रान्ता जलधि षड्गैर्भौनतौ ताद्गुरुश्चेत् इति लक्षणसमन्वयः एवं मन्दाक्रान्ताजलधिषड् इति त्रयं त्रयम् एकत्रीकृत्य ग्रुप् निर्माणं कर्तव्यं। तत्र मकारः मगनः, भगनः, नगनः, तगनः, पुनश्च तगनः तथा गुरु। गुरुः गुरु इति दीर्घ वर्तते खलु, गुरु नाम गुरुद्वयं चेत् मकार भकार नकार तकार तकार गुरुद्वयम् इति लक्षणं वर्तते। तत्र कुत्र कुत्र किं भवेत्? पॉज भवेत्। तस्य कृते उच्यते जलधि षड्गैः। जलधि चत्वारः समुद्राः मन्दाक्रान्ता इति एकं चत्वारः शब्दाः। ततः षड्गैः, ततः षट् षट् शब्दैः तत्र किं कर्तव्यं? विरामः, यतिः स्वीकर्तव्यः। उदाहरणं किं पश्यामः। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तङ्गमितमहिमा वर्षभोग्येन भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु एवमिदं वृत्तं गच्छति। तत्र लक्षणसमन्वयः कथं भवेत्? एकः मकारः मगनः सर्वगुरु, ततः भगनः आदिगुरु, नगनः सर्वलघु, तगणः अन्त्यलघु, तगणः अन्त्यलघु, गुरु गुरु इति लक्षणस्य समन्वयः। अत्र पश्यामश्चेत् कश्चित् का, अत्र सर्वगुरु वर्तते। कः अपि गुरु, यस्मात् अग्रे संयोगः अस्ति। इवं चि अपि गुरु वर्तते, कस्मात् अग्रे पुनः संयोगः वर्तते, संयुक्ताक्षर वर्तते। का अपि गुरु अपि, सर्वगुरुः कश्चित् का। ता वि र, ता इति गुरु, वि र इति लघु लघु, ह गुरु, ह गुरु इति सर्वलघु वर्तते। ततः नास्वाधि इति अन्त्यलघु तगणः। कात्र, Like here. No, it's not. निराज, This will be a small. No. अग्रे
कारात्र गुरु गुरु लघु इति कृत्वा अन्ते गुरुद्वयं मत्तः इति गुरुगुरु इति कृत्वा सर्वत्र अयं मन्दाक्रान्तः दृश्यते। अर्थः कः अस्य पदस्य? वस्तुतः अत्र मध्ये मध्ये विरामः स्वीकर्तव्यः, किन्तु इदम् एकं पदं कश्चित् कान्ताविरह गुरुणा इति एकं पदं वर्तते। कश्चित् संवन् कान्ताविरह गुरुणा, कान्ता पत्नी, विरह दीर्घ, विरह नाम सेपरेशन, गुरुणा विरह गुरुणा स्वाधिकारात् प्रमत्तः संजातः कश्चित् पुरुषः कश्चित् यक्षः स्वकान्ताविरह गुरुणा स्वाधिकारात् प्रमत्तः संजातः। सः तस्य सकाशे याः याः शक्तयः अथवा ये सामर्थ्याः आसन् तेभ्यः सामर्थ्येभ्यः तेभ्यः अधिकारिभ्यः सः किम् अभूत्? प्रमत्तः अभूत् इति कृत्वा तस्य सर्वाः शक्तयः निष्पादिता अथवा निष्कारिताः, दूरीकृताः। कस्मात्? यतो हि सः कान्तामध्ये लग्नः आसीत्, नाम कान्तायाः चिन्तने मग्नः आसीत् इति कृत्वा तस्य यत्किमपि कार्यं प्रदत्तम् आसीत् तत् कार्यं कर्तुं सः न शक्तः अभूत्। ततः कुपितः कुबेरः यक्षाय शापम् अयच्छत्। तत्र उच्यते शापेन अस्तङ्गमित महिमा, तस्य यः महिमा आसीत्, कस्य? यक्षस्य यत् सामर्थ्यम् आसीत् तत्सर्वं महिमा, सः महिमा अस्तङ्गमित। तस्मात् शापेन, कुबेरस्य शापेन सर्वाः शक्तयः दूरीभूताः। शापः कति दिनात्मकः आसीत्? वर्षभोग्येन भर्तुः। भर्तुः शापः आसीत् कति दिनात्मकः? वर्ष, एकवर्षात्मकः वर्षभोग्येन। सः किम् अकरोत्? सः कश्चित् यक्षः किम् अकरोत्? चक्रे। किं चक्रे? वसतिं चक्रे, निवासं चक्रे। स कुत्रचित् उषितवान्, स्थितवान् इति अर्थः। कुत्र? रामगिरि आश्रमेषु। रामगिरि पर्वतः वर्तते, नाम नागपुरे, अस्माकं नागपुरशहरं यत्र कालिदासः निवासं कृतवान् तत्र एव सः यक्षः तत्र निवासं कृतवान् इति वदन्ति रामगिरि आश्रमेषु। किन्तु तद् आश्रमं कीदृशम् आसीत्? स्निग्धच्छाया तरुषु, तस्मिन् आश्रमे तस्मिन् पर्वते स्निग्धच्छायायुक्ततरवः आसन्। पुनः किम् आसीत्? जनकतनया स्नानपुण्योदकेषु रामगिरि आश्रमेषु, यस्मिन् स्थाने साक्षात् जनकतनया सीता, तया स्नानम् इत्यादिकं कृतमासीत् यदा ते लङ्कायां नाम वने आसन्, वनवासे आसन्, तदा सीता अपि तत्र उषितवती इति कथा वर्तते। भगवान् रामः सीतामय्या अपि तत्र आसीत्। तत्र स्नानादिकं कर्तुं तत्र कुण्डम् इत्यादिकम् आसीत्। तस्मिन् स्थाने निर्मितं यदाश्रमं तत्र अयं यक्षः अपि वसतिं चकार, वसतिं चक्रे इति श्लोकस्य अर्थः मया प्रतिपादितः। वस्तुतः मन्दाक्रान्ता अस्मिन् वृत्ते सम्पूर्णं मेघदूतं वर्तते। तथैव एकः श्लोकः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं, मन्दाक्रान्तामध्ये इदं वर्तते। इतोपि एकः प्रह्लादस्य व्यसनममितं दैत्यवर्गस्य दम्भं स्तम्भं वक्षः स्थलमपि रिपोर्योगपद्येन भेत्तुं बद्धश्रद्धं पुरुषवपुषा मिश्रिते विश्वदृष्टे द्रष्टारोचिर्विशदभुवने रंहसा सिंहवेशे इति तम्पुरामायणे अयं श्लोकः आयाति यत्र नृसिंहस्य वर्णनं प्रचलति। अग्रिमः
अग्रिमं वृत्तं प्रसिद्धं शार्दूलविक्रीडितं। शार्दूल नाम सिंहस्य शावकः। सः यथा सुंदरतया चलति, तस्य चलनं बहु सुंदरं भवति, है ना। तो उसके जैसा शार्दूल विक्रीडितम, यथा शार्दूलः विक्रीडति, यथा सम्यक् विक्रीडितं चलति, तथैव इदं वृत्तमपि गच्छति। सूर्याश्वैर्यदिमः सजौ सततगाः शार्दूल विक्रीडितम्। सूर्याश्वैर्यदिमः सजौ सततगाः शार्दूल विक्रीडितम्। सूर्याश्वैर्यदिमः सजौ सततगाः शार्दूल विक्रीडितम्। सूर्याश्वैर्यदिमः सजौ सततगाः शार्दूल विक्रीडितम् इति लक्षणं वर्तते। सूर्य, कति सूर्याः भवन्ति, कति अश्वाः भवन्ति? 12 सूर्याः। 12 शब्दान्तरात् तत्र यतिः स्वीकर्तव्यः। ततः सप्ताश्वाः, सप्ताश्वात् परं पुनः अन्यः यतिः आयाति, विरामः आयाति। तस्य लक्षणसमन्वयं कर्तुं तत्र पूर्वं तत्र प्रदत्तं वर्तते। सगणः, जगणः, सगणः, तगणः, तगणः, गुरुः। सगणः जगणः सर्वगुरु, सॉरी, सूर्याश्वैर यदि मह नाम मगणः, सगणः, जगणः, सगणः, तगणः, तगणः, गुरु। 3, 6, 9, 12, 15, 18 and 19. Yes. So 3, 3, 3, 3, 3, 3 and one more. So 19 syllable will be there. First is Maganaha, Sarvaguru Maganaha. आदि अंत्य गुरु सगणः, मध्य गुरु जगणः, अंत्य गुरु पुनः सगणः, अंत्य लघु तगणः, अंत्य लघु जगण तगणः, पुनश्च एकः गुरु अक्षरम्। सूर्याश्वै अत्र पुनः गुरु वर्तते। यदि मह अंत्य गुरु सगणः, मध्य गुरु जगणः सजौस, ततः पुनः सगणः अंत्य गुरुः सगणः ततगाः। शार्दूल अंत्य लघु तगणः, विक्रीडी अत्रापि अंत्य लघु तगणः, गुरु इति अक्षरम्। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर् वेदैः साङ्गपदक्रमोपनिषदैर् गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा। देवाय तस्मै नमः, देवाय तस्मै नमः, तस्मै देवाय नमः। तस्मै देवाय नमः। I salute to that God. Which God? यं ब्रह्मा वरुणेन्द्र रुद्र मरुतः। यं देवं साक्षात् ब्रह्मा, वरुण, इंद्र, रुद्र, मरुतः आदि सर्वेपि स्तुन्वन्ति, स्तुवन्ति दिव्यैः स्तवैः, दिव्यैः स्तोत्रैः यं देवं साक्षात् ब्रह्मा, वरुण, रुद्र, इंद्र इत्यादिकं सर्वे स्तुवन्ति। तम् अथवा तस्मै देवाय नमः। वेदैः सांगपदक्रमोपनिषदैः गायन्ति यं सामगाः। यं साक्षात् सामगाः उपनिषदः
वेदाः गायन्ति तस्मै देवाय नमः। गायन्ति यं सामगाः यस्यान्तं न विदुः यस्य अन्तं साक्षात् सुरगणाः अपि न विदुः तस्मै देवाय नमः इत्यादिकं सर्वं वर्तते। भवन्तः अधुना अर्थमपि कर्तुं पारयन्ति इति कृत्वा अहं त्यजामि। अग्रिमः श्लोकः वर्तते या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। निःशेषजाड्यापहा इति एकः शब्दः वस्तुतः। Is Ramo Rajamani is the Sardur Vikridit, right? Ramo Rajamani Sada Vijayate Ram Ramesham Bhaje. एतदपि समन्वयं यथा कर्तुं शक्यते। यं ब्रह्मा सर्वगुरुः वरुणे अत्र ने इति गुरु वर्तते। इन्द्र रुद्र अत्र मध्यगुरु वर्तते। यस् रु इति गुरु वर्तते अस्मात् अत्र संयोगः वर्तते। ततः मरुत मरुतस् इत्यत्र गुरु वर्तते पुनः तकारः गुरु। स्तुन्वन्ति अत्रापि सर्वं गुरु गुरु लघु वर्तते। दिव्यैः स्त अत्रापि मध्यगुरु गुरु गुरु लघु करेक्ट अन्त्य गुरु पुनः तद्वदेव सर्वत्र अवगन्तव्यम्। शार्दूलविक्रीडितम् भागवतस्य प्रथम एव श्लोकः जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्मविदान्ति कवये मुह्यन्ति तेषो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि। अत्र धाम्ना इति अभूत् इत धाम्ना इति भवेत्। धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि इति। अन्नपूर्णा स्तोत्रमपि अस्मिन्नेव वृत्ते वर्तते। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपापनिकरी प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी। सम्पूर्णम् अन्नपूर्णा स्तोत्रं शार्दूले एव विद्यते। शार्दूलविक्रीडिते। इतोपि बहूनि स्तोत्राणि अस्मिन्नेव वृत्ते सन्ति यथा मीनाक्षि पंचरत्नम् उद्यद्भानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बौष्ठीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुर्ब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहम् कारुण्यवारां निधिम्।
तथा दक्षिणामूर्तिस्तोत्रमपि अस्मिन्नेव वृत्ते वर्तते। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये इति। शिवमानस पूजा अपि अस्मिन्नेव वृत्ते वर्तते। रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितमृगमदामुदाङ्कितं चन्दनम् जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यताम् इति मानसपूजा वर्तते। मनसा कृता पूजा मानसपूजा। वस्तुतः षोडशोपचारपूजा या वर्तते खलु सा सर्वं मनसा एव क्रियते। अनेन श्लोकेन उच्यते हे भगवान्, हे पशुपते, हे दयानिधे, हे देव, हृत्कल्पितम् इदं सर्वं वर्तते, मया हृदयेन एव कल्पितं निर्मितं वर्तते, तत्सर्वं गृह्यताम्। किं किं कृतं मया? रत्नैः कल्पितमासनं, रत्नैः कल्पितम् अस्ति आसनम्, आसनं कृतं वर्तते, निर्मितं वर्तते। कैः? सामान्य आसनं न, साक्षात् रत्नैः कृतं। वचने किमर्थं दरिद्रता? साक्षात् रत्नानाम् उपयोगं कृत्वा मया आसनं निर्मितम् अस्ति, गृह्यताम् इदम्। पुनः हिमजलैः स्नानम्। हिमजलैः नाम गंगा तथा हिमालय इत्यतः यद् निष्पद्यते तैः सुजलैः मया भवतः स्नानं विहितं वर्तते। स्नानात् परं किं? दिव्याम्बरम्, नानारत्नविभूषितं दिव्याम्बरम्, नानारत्नविभूषितं मृगमदमोदाङ्कितं चन्दनम् इति अपि वर्तते। दिव्याम्बरं नाम दिव्यवस्त्रमहं प्रयच्छामि, पुनः विभूषणार्थम् आभूषणार्थं नानारत्नविभूषितम् अलङ्कारान् अहं प्रददामि। ततः मृगमदमोदाङ्कितं चन्दनं, मृगस्य यत् मोदाङ्कितं यत् चन्दनं वर्तते तत् समर्पयामि। पुनश्च जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा बिल्वपत्र तैः रचितं यत् पुष्प आदि धूपम् इत्यादिकं वर्तते तत्सर्वं समर्पयामि। पुनश्च दीपं समर्पयामि। हे देव, हे दयानिधे, ओ पशुपते, हृत्कल्पितमिदं सर्वं वर्तते, गृह्यताम् इति प्रार्थना। संपूर्णं शिवमानस पूजा स्तोत्रम् अस्मिन्नेव शार्दूलविक्रीडिते वर्तते। अग्रिमः एकः स्रग्धरां पश्यामः। स्रग्धरा इति वृत्तं, तस्य लक्षणमिदं म्रब्धैर्याणां त्रयेण त्रिमुनियतियुता स्रग्धरा कीर्तितेयम्। म्रब्धैर्याणां त्रयेण त्रिमुनियतियुता स्रग्धरा कीर्तितेयम् इति लक्षणं। तत्र पुनः अक्षरत्रयं स्वीकृत्य गणं कृत्वा तत्र एवं लक्षणं भवति। म्रब्धैर्या, अत्र मगनः, मगनः नाम सर्वगुरुः मगनः। ततः आगच्छति रगणः, म्र इत्यत्र र वर्तते खलु। म्र, रगणः नाम मध्य लघु रगणः। म्र घ्न, घ्न इत्यत्र भकारः नकारः। भगणः नाम किम्? आदिगुरुः भगनः। म्र घ्न भकारः नगनः। नगनः पुनः नगनमध्ये किं वर्तते? सर्वलघु नगनः। ततः यगणः, यगणमध्ये किं वर्तते? आदिलघुः यगणः।
पुनः एकं यगनः, यगन यगन इति स्वीकर्तव्यम्। एवं त्रयेण त्रिमुनि यतियुता, त्रिमुनि यतियुता, त्रिमुनि नाम तत्र एवं त्रिमुनीनां समूहः सप्त सप्त सप्त, तत्र यतिः भविष्यति। सः एव श्रद्धरा कीर्तितेयम् इति उच्यते। तस्यैव नाम श्रद्धरा। कः श्रद्धरा उच्यते यत्र मगनः रगणः भगनः नगनः यगनः यगनः इति आयाति, पुनश्च सप्त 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 अक्षरात्मकः यति वर्तते। 7 1 7 7 2 14 7 3 21 एकविंशति अक्षरात्मकम् इदं वृत्तं वर्तते। उदाहरणं पश्यामः। रामं कामारिसेव्यं भवभयहरणं कालमत्तेव सिंहं योगीन्द्रं ज्ञानगम्यं गुणनिधिमजितं निर्गुणं निर्विकारं मायातीतं सुरेशं खलवधनिरतं ब्रह्मवृन्दैकवन्द्यं वन्दे कुन्दावदातम् सरसिजनयनं देवमूर्वीशरूपम् इति लक्षणसमन्वयं पूर्वं कुर्मः। रामं का सर्वगुरुः मगनः, मारीसे मध्यलघु रगणः, व्यंभव आदिगुरुः भगनः, भयः अत्र एरो दर्शयामि। भ रामं कामारि सेव्यं भव, भयः सर्वलघु नगनः, रणं का आदिलघु यगनः, लमते आदिलघु पुनः यकारः। ओके, मगनः रगणः भगनः नगनः यानां त्रयेण इति उच्यते। क्षम्यतां, यानां त्रयेण नाम यगन त्रिवारम् आयाति, यगनः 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 इति कृत्वा तत्र 21 अक्षराणि भवन्ति। पुनः एकवारं रामं का इति एकः ग्रुप्, मारीसे व्यं भव इतः परं यगनः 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 भविष्यति। रणं का यगनः आदिगुरुः, लमत्ते ल इज शॉर्ट, म इज गुरु, ते इज गुरु, भ सिंहम इत्यत्र पुनः भ इज लघु, सिंहम इत्यत्र गुरु गुरु वर्तते। तद्वत् योगीन्द्रं ज्ञानगम्यं, योगीन्द्रम् इत्यत्र सर्वगुरु, ज्ञानग ज्ञानग इत्यत्र ज्ञानगम मध्य लघु रगणः, म्यं गुण इत्यत्रापि आदिगुरु भगनः, निधिम सर्वलघु नगनः, जीतं निर इत्यत्र आदिलघु यगणः, गुणं नि आदिलघु यगणः, विकारम आदिलघुः। एवं सर्वत्र लक्षणम् अवगन्तव्यम्। रामं कामारि सेव्यम्। एकम् इतोपि मालविकाग्निमित्रे अयं श्लोकः भवति। एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यस्वयं कृत्तिवासाः कान्तासम्मिश्र देहो
कांता सम्मिश्र देहो 1 2 3 4 5 6 7 I think there is a Kanta Sammita Shradeho. तत्र वस्तुतः दे इत्यत्र विरामः भवेत् कांता सम्मित श्रदे कांता सम्मिश्र देहोप्य विषय मनसा यः परस्तात् यतीनां सप्त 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 इति भवेत् वस्तुतः वस्तुतः किं भवति यत्र उचितम् अक्षरम् आयाति तत्र एव यतिः स्वीकर्तव्यः नाम यद् अयं तु एकः एव शब्दः वर्तते अधुना इति कृत्वा तत्र मध्ये विरामं न स्वीकृत्य साक्षात् अग्रे गच्छामः कान्ता सम्मीत एक निमिषम् एकवारं गणनां करोमि 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 अत्र सम्मिश्र एवं भवेत् अधुना सम्यक् भविष्यति कान्ता सम्मिश्र देहोऽप्यविषय मनसां यः परस्तात् यतीनाम् अष्टाभिर्यस्य कृत्स्नम् जगदपि तनुभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु सवस्तामसिं वृत्तिमीशः तत्र बहवः दोषाः सन्ति इदमेकं श्रद्धता तथैव इदमेकम् अप्पय दीक्षितेन रचितं शिवविषयकः अयं श्लोकः वर्तते तं कृत्वा वयं विरमामः मोलौ गंगा शशाङ्कौ करचरणतले शीतलाङ्गा भुजङ्गाः वामे भार्या दयार्द्रा हिमगिरिदुहिता चन्दनं सर्वभागे इत्थं शीतं प्रभूतं तव कनकसभा नातसोढुं क्वशक्तिः चित्ते निर्वेदतप्ते यदि भवति न ते नित्यवासो मदीये शिवस्य तत्र वर्णं वर्तते मौलौ वर्तते मया मौलौ इति पठितम् आसीत् मौलौ गंगा शशाङ्कौ यस्य मौलौ यस्य जटायां मस्तके गंगा तथा शशाङ्कः वर्तते गंगा च चन्द्रश्च वर्तते पुनः करचरणतले शीतलाङ्गा भुजङ्गाः यस्य अंगं शीतलं भवति नाम सर्पाणां भुजङ्गाणाम् अंगं सर्वदा शीतलं भवति भवद्भिः कदाचित् स्पृष्टम् आसीत् स्यात् अस्ति वा सर्पः कदापि टच कृतः वर्तते न कर्तव्यः खलु भुजङ्गः शीतलः भवति इति जनाः मन्यन्ते अहमपि न जानामि शीतलः भवति वा न वा तस्य करचरणतले नाम सर्व तस्य देहे तस्य करे तस्य चरणे सर्वत्रापि शीतलाङ्गाः भुजङ्गा इतस्ततः भ्रमन्ति तस्य वामभागे दयार्द्रा हिमगिरिसुता हिमगिरिदुहिता वर्तते पार्वती वर्तते चन्दनं सर्वभागे यस्य सर्वभागे सर्वाङ्गे चन्दनं वर्तते इत्थं शीतं प्रभूतं नाम पश्यन्तु शशाङ्कः गंगा उभावपि शीतं पुनः सर्पाः अपि शीताः